तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। दित्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रमारब्धम्। दित्यादिभ्यः पत्युत्तरपदाच्च प्राग्दीव्यतीयेषु अर्थेषु न्यः स्यात् इति अणोपवादः। प्राग्दीव्यतोऽण्णिति यः अण् प्राप्यते तस्यापत्यम् इत्यादिषु अर्थेषु सः अण् न भवति। यतो हि विशिष्य अनेन सूत्रेण ण्यप्रत्ययः एतेभ्यः शब्देभ्यः उक्तः वर्तते। इदानीम् एकैकम् उदाहरणं पश्यामः। प्रथममस्ति दैत्यः। दितेः अपत्यं पुमान् दैत्यः इति रूपम्। दितेः अपत्यं पुमान् इति लौकिकविग्रहः। दिति ङस् ण्य इति अलौकिकविग्रहः। इदानीं दित्यादित्यादित्यपत्युत्तरपदान्यः इति सूत्रेण ण्यप्रत्ययः। अतः दिति ङस् ण्य इति स्थिते कृत्तद्धितसमासाश्च इति सूत्रेण तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञायां सुपो धातुप्रातिपदिकयोः इति प्रातिपदिकावयवस्य सुपः इत्युक्ते ङस् प्रत्ययस्य लुक् भवति। तर्हि दिति ण्य इति वर्तते। इदानीं णकारस्य चुटु इति सूत्रेण इत् संज्ञा भवति, तस्य लोपः इति लोपे दिति य इत्यवस्थायाम् आदिवृद्धौ केन सूत्रेण तद्धितेष्वचामादेः इति सूत्रेण णिति तद्धिते आदिवृद्धौ दैति य इत्यवस्थायां यस्येति च इति सूत्रेण दैति इति इकारस्य लोपे दैत् य दैत्य इत्यस्मात् प्रातिपदिकात् प्रथमाविभक्तौ एकवचनप्रत्यये सुप्रत्यये दैत्य सु उपदेशजननासिक इति तस्य लोपः दैत्य स ससजुषोरुः दैत्य रु उकारस्य उपदेशजननासिक इति तस्य लोपः दैत्य ऋ खरवसानयोर्विसर्जनीयः इति विसर्गे दैत्यः इति सुप्तिङन्तं पदं सुबन्तं पदं निष्पद्यते। एवं दैत्यः इति शब्दस्य प्रक्रिया। दितेः अपत्यादिकं प्राग्दीव्यतीयेषु अर्थेषु इति उक्तं खलु। अतः यः कोऽपि अर्थः स्वीकर्तुं शक्यः। एवमेव द्वितीयम् उदाहरणमस्ति अदितेः अपत्यम् आदित्यः। अत्रापि एवमेव प्रक्रिया। दैत्यः इत्यत्र यथा प्रक्रिया कृता तथैव। एवं आदित्यस्य अपत्यम्
आदित्यशब्दोऽपि अस्ति अत्र। अदितेः अपत्यमपि आदित्यः, आदित्यस्य अपत्यमपि आदित्यः। कथम्? आदित्य ङस् ण्य इति अस्ति, आदित्य य इति वर्तते। इदानीम् आदित्यस्य अपत्यम् इत्यर्थे अपत्यार्थे यदा तद्धितप्रत्ययः क्रियते आदित्य य इत्यवस्थायाम् इदानीम् अकारस्य चेति च इति लोपे आदित्य य अनन्तरम् आपत्यस्य च तद्धितेनाति इति अग्रे सूत्रम् उच्यते। तेन सूत्रेण यकारस्य लोपे अथवा तत्र हलो यमां यमि लोपः, हलः परस्य यमः लोपः वा स्यात् यमि परे इति विकल्पेन लोपे आदित्य इति एकयकारकं रूपं द्वियकारकमपि रूपं भवति। अतः आदित्यः आदित्यः एवं रूपेण यकारस्य द्वित्वमपि भवति। तत्कदा आदित्यस्य अपत्यम् इत्यर्थे यदा तत्र विग्रहः क्रियते तदा यकारद्वयं कदाचित् श्रूयते, कदाचित् एकः यकारः श्रूयते। एवमेव पत्युत्तरपदम् इति उक्तं। प्रजापतेः अपत्यं पुमान् प्राजापत्यः इति। प्रजापति अत्र पत्युत्तरपदः अयं शब्दः। पति इति शब्दः उत्तरपदे अस्ति, प्रजा इति शब्दः पूर्वपदे अस्ति। अतः पत्युत्तरपदात् अपत्याद्यर्थे ण्यप्रत्ययः। अयं प्रजापतिशब्दः अश्वपत्यादिगणे नास्ति, अतः अण् प्रत्ययः नास्ति, अपि तु अनेन सूत्रेण ण्यप्रत्ययः एव। अतः प्रजापति ण्य आदिवृद्ध्यादिकं भवति। प्राजापत्य यस्येति च इकारलोपे प्राजापत्यः इति विभक्तिकार्यम्। इदानीं बालमनोरमायाम् अवलोकयामः। दित्यादिभ्यः इति दिति अदिति आदित्य एतेभ्यः इत्यर्थः। पत्युत्तरपदादिति पतिः उत्तरपदं यस्य सः पत्युत्तरपदः, तस्मात् पत्युत्तरपदात् शब्दात् इति तात्पर्यम्। अतः अथवा पतिः उत्तरपदं यस्य तत् पत्युत्तरपदं प्रातिपदिकम् एवमपि वक्तुं शक्यते। अतः पत्युत्तरपदात् इति तत् बहुव्रीहि समासः अस्ति। पतिः उत्तरपदं यस्मात् तत् यस्य तत् इति पत्युत्तरपदं प्रातिपदिकम् इति चेत् बहुव्रीहि समासः। अनन्तरं तत्र द्वन्द्वसमासः क्रियते। दितिश्च अदितिश्च आदित्यश्च पत्युत्तरपदश्च एतेषां समाहारः चार्थे द्वन्द्वः। अतः दित्यदित्यादित्यपत्युत्तरपदं तस्मात् दित्यदित्यादित्यपत्युत्तरपदात् एवं रूपेण अत्र प्रथमं बहुव्रीहि समासः करणीयः। पतिः उत्तरपदं यस्य तत् इति प्रथमं बहुव्रीहि समासं कृत्वा अनन्तरं द्वन्द्वसमासः करणीयः। यदि प्रथममेव द्वन्द्वसमासः क्रियेत तर्हि किं भवति? दितिश्च अदितिश्च आदित्यश्च पतिश्च उत्तरपदञ्च एवं स्यात् खलु। एतानि पदानि सन्ति दित्यदित्यादित्यपत्युत्तरपदात् इति। तर्हि उत्तरपदमिति सर्वत्र युज्येत द्वन्द्वान्ते श्रूयमाणं पदम्, अथवा उत्तरपदमिति किञ्चित् भिन्नं स्यात्। पति इति शब्दः कश्चन भिन्नः स्यात्, यथा दिति अदिति आदित्य इति भिन्नशब्दः, तद्वत् पतिशब्दः भिन्नः उत्तरपदशब्दः भिन्नः एवं रूपेण तत्र अनिष्टं स्यात्। अतः किमुक्तं? प्रथमं पत्युत्तरपदम् इत्यत्र अभीष्टम् अर्थं साधयितुं बहुव्रीहि समासः आदौ करणीयः, अनन्तरं द्वन्द्वसमासः करणीयः,
समाहारे द्वन्द्वः करणीयः येन अभीप्सितः अर्थः सिद्ध्यति इति। सः तद्व्याख्यानं तत्र तत्त्वबोधिन्यां लिखितः अस्ति, अग्रे पश्यामः। इदानीं प्राग्दीव्यतीयेषु अर्थेषु इति प्राग्दीव्यतः इत्यनुवृत्तेः प्राग्दीव्यतोण् इति अनुवृत्तेः प्राग्दीव्यतीयेषु अर्थेषु ण्यप्रत्ययो भवति इति तात्पर्यम्। अणोपवादः इति अणः अयम् अपवादः। प्राग्दीव्यतोण् इति यः अण्वर्तते नाम तस्यापत्यम् इत्यादि सूत्रैः सामान्यसूत्रैः यः अण् प्रत्ययः विधीयते तस्यापत्यम् इत्याद्यर्थेषु प्राग्दीव्यतीयेषु सः अण् अत्र न भवति। किमर्थम् इत्युक्ते एतेभ्यः शब्देभ्यः विशिष्य विशेषरूपेण उक्तत्वात् ण्यप्रत्ययः एतेभ्यः एव भवति इति विशेषरूपेण तत्र उक्तः वर्तते। एवमेव दैत्यः इति दितेः अपत्यमिति विग्रहः, दितेः ण्यप्रत्ययः, चुटु इति नकारः इत आदिवृद्धिः यस्येति च इति इकारलोपः। प्रक्रिया तु अस्माभिः उक्ता एव अस्ति, अतः प्रक्रियाविषये पुनः चिन्ता नास्ति। अदितेः आदित्यस्य वा अपत्यादि इति शेषः। तत्र मूले किमुक्तम्? अदितेः आदित्यस्य वा इति उक्तम्। कस्मिन् अर्थे इत्युक्ते अपत्याद्यर्थे इति शेषः। आदित्यः इति नाम अदितेः आदित्यस्य वा अपत्याद्यर्थे आदित्यः इति शब्दः निष्पद्यते। इदानीं तत्र अपत्यार्थे काचन प्रक्रिया भिन्ना भवति, जाताद्यर्थे काचित् प्रक्रिया भिन्ना भवति। कथमिति चेत् इदानीं तत्र व्याख्याने आरभ्यते। जाताद्यर्थे अदितेः अपत्यम् अथवा आदित्यस्य अपत्यम् इति जातः, अदितेः अदितौ जातः अथवा आदित्ये जातः, तत्र जातः इत्यर्थे जाताद्यर्थे ण्यप्रत्यये, अनेन सूत्रेण ण्यप्रत्यये आदिवृद्धौ यस्येति च इति लोपे आदित्य इति रूपं भवति। नाम अदितेः अदितौ जातः इत्यर्थे आदित्यः इति रूपं जातम्। इदानीम् आदित्यशब्दात्, आदित्यशब्दः अपि अस्ति खलु, आदित्यशब्दात् जाताद्यर्थे ण्यप्रत्ययं कुर्मः। आदित्य ण्य इति अस्ति। तत्र आदिवृद्धौ यस्येति च इति अकारलोपे किं भवति? आदित्यु य इति भवति। इदानीं आदित्यु य इत्यवस्थायां यणोमयो द्वे वाच्ये इति अस्ति खलु। मयः परस्य यणः द्वे वास्तः, तर्हि आदित्यु य इदानीमेव यकारद्वयमस्ति, पुनः इतोपि एकः यकारः आगच्छति। यणोमयो द्वे वाच्ये इति वार्तिकेन मयः परस्य यणः, नाम यणः इति षष्ठी इति पक्षे मयि भवति तकारः, आदित् तकारः मयि प्रत्याहारः भवति। अग्रे यकारः यण् भवति, तस्य यकारस्य द्वित्वं यणः मयः द्वे वाच्ये। द्वित्वे यकारत्रयं भवति, आदित् यु यु य इति यकारत्रयम् इति पूर्वयकारस्य द्वित्वे, नाम आदित्यु य इत्यवस्थायां प्रथमयकारस्य द्वित्वे यकारद्वयं जातम्। आदित् यु यु अन्ते यः य ण्यप्रत्ययस्य यकारः अस्ति सः तथैव अस्ति। तर्हि आदित्यु यु य इति जातं, यकारत्रयं जातम्। इदानीं हलो यमां यमिलोपः, हलो यमां यमिलोपः इति सूत्रेण
आद्ययकारस्य लोपे आद्ययकारस्य लोपः क्रियते हलः परस्य हल् इत्युक्ते तकारः आदित् इति तकारः हलः परस्य यमः यमः इत्युक्ते यकारत्रयमस्ति खलु तत्र प्रथमयकारः यम् तस्य लोपः भवति कदा द्वितीययकारे परे तृतीययकारस्तु अग्रे अस्ति अतः आदित् यु यु य इत्यत्र आद्ययकारस्य प्रथमयकारस्य लोपो भवति विकल्पेन लोपः भवति चेत् इदानीं कति यकाराः अवशिष्टाः द्वौ यकारौ यकारद्वयम् अवशिष्टं तदेव उच्यते द्वियकारं रूपम् आदित्यशब्दात् जाताद्यर्थेण्यप्रत्यये यणोमयोद्वेवाच्ये इति द्वित्वे यकारत्रयं जातं तत्र आद्ययकारस्य हलोयमाम्यमि लोपः इति सूत्रेण विकल्पेन लोपः जातश्चेत् यकारद्वयं श्रूयते अतः आदित् यु य इति इदानीं स्थितिः द्वित्वाभावे इत्युक्ते यणोमयोद्वेवाच्ये इति सूत्रेण द्वित्वं कृतमासीत् तदपि विकल्पेन खलु यणोमयोद्वेवाच्ये मयः परस्य यणः द्वे वास्तः सर्वं द्वित्वं विकल्पेन इति उक्तम् अतः यणोमयोद्वेवाच्ये इत्यपि विकल्पेन भवति अतः इदानीं तेन वार्तिकेन द्वित्वं न कुर्मः यकारस्य द्वित्वं न कुर्मः तर्हि किं भवति कति यकाराः द्वावेव यकारस्य द्वित्वं कृत्वा लोपं कुर्मश्चेत् यकारद्वयं द्वित्वमेव न कुर्मश्चेदपि यकारद्वयम् अतः द्वित्वाभावे यणोमयोद्वेवाच्ये इति सूत्रेण यकारस्य द्वित्वं न कुर्मः तर्हि आदित्यु य इति लोपे च असति द्वियकारमेव यकारद्वयमेव रूपम् यकारद्वयमस्ति असति द्वित्वे नाम इदानीं द्वित्वं न कुर्मः किमस्ति आदित् य य इति वर्तते आदित्य य खलु नाम यस्येति आकारलोपे आदित्यु य इति आदितः आरभ्य अस्ति इदानीं वयं द्वित्वं न कुर्मः असति द्वित्वे यकारलोपं कुर्मः केन हलो यमो यमां लोपः तेन सूत्रेण लोपे कति यकाराः अवशिष्टाः आदित् यु य इत्यवस्थायां हलः परस्य इत्युक्ते तकारात् परस्य यकारस्य नाम आद्ययकारस्य लोपो भवति विकल्पेन यमि परे यकारे परे तर्हि आद्ययकारस्य लोपो जातः विकल्पेन तर्हि इदानीम् आदित्य इति एकयकारकं रूपम् एकः एव यकारः अवशिष्यते एतावत्पर्यन्तम् अवगतम् असति द्वित्वे यकारलोपे च सति एकयकारकं रूपम् इति एतत् कदा भवति इत्युक्ते आदित्यस्य जाताद्यर्थे अदितेः जाताद्यर्थे आदित्यः इति कृतम् आदित्ये जातः एवं रूपेण विग्रहं कृत्वा रूपं साधयामश्चेत् तत्र त्रियकारकं रूपं द्वियकारकं रूपम् एकयकारकं रूपम् इति तत्र रूपत्रयम् इदानीं विकल्पेन साधितमस्ति अनन्तरं इदानीं अनपत्यत्वात् आपत्यस्य च तद्धितेनाति इति यलोपो न इति उच्यते इदानीम् एतावत्पर्यन्तं किं जातम् एकयकारकं रूपं जातं तत्र
आदित्ये जातः इत्यादि विग्रहः कृतः। आदित्यस्य अपत्यम् इति विग्रहः इदानीं न कृतः। इदानीं जाताद्यर्थे एव आरब्धं खलु व्याख्याने, अतः प्रक्रियाभेदं दर्शयति व्याख्याने। अनपत्यत्वात् आपत्यस्य च इति यलोपो न, आपत्यस्य च तद्धितेनाति इति अग्रे सूत्रसङ्ख्या 1082 कौमुद्यां 1082 सूत्र अग्रे अस्ति। आपत्यस्य च तद्धितेनाति इति। हलः परस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे न तु आकारे। अनाति, आति नाम आकारे परे न इत्यर्थः। हलः परस्य अपत्ययकारस्य नाम हलः परस्य अपत्ययकारस्य इत्युक्ते इदानीं पश्यन्तु, आदित् य एकः एव यकारः अस्ति। इदानीं कः सः यकारः? प्रत्ययस्य खलु, प्रत्ययस्य प्रत्यययकारः अस्ति तत्र अग्रे। यतोहि आदित्य इत्यत्र यकारः गतः, अग्रे प्रत्ययस्य यकारः अवशिष्टः। इदानीं तस्यापि लोपस्य प्रसङ्गः। कथम् इत्युक्ते आपत्यस्य च तद्धितेनाति इति। परन्तु इदानीम् अत्र अपत्यार्थे तद्धितप्रत्ययः नास्ति। कस्मिन् अर्थे अस्ति? जाताद्यर्थे इदानीं विवक्ष्यते। अतः हलः परस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे इति अस्ति। इदानीम् अत्र एवं रूपेण निमित्तमेव नास्ति। हलः परस्य इति स्वीकुर्मश्चेत् किमस्ति? इदानीं हल् नाम आदित् इति तकारं स्वीकुर्मः। अपत्ययकारस्य इति अपत्ययकारः नास्ति। पुनः तद्धिते परे तद् तु नास्ति एव। अतः आपत्यस्य च तद्धितेनाति इति सूत्रेण यकारलोपः नास्ति इति तदेव अत्र व्याख्याने लिखितम्। अनपत्यत्वात् आपत्यस्य च इति यलोपो नास्ति, यकारलोपो नास्ति। अदितेः अपत्ये, इदानीम् अपत्यार्थे उच्यते। तदा प्रक्रिया कथं भवति इति अवलोकयामः। अदितेः अपत्ये अनेन सूत्रेण ण्यप्रत्यये एवं आदित्यशब्दात् पुनः अपत्येण्ये, अदितेः वा आदित्यस्य वा अपत्यम् इत्यर्थे ण्यप्रत्ययः कृतः। इदानीम् आदित्य य इति अस्ति। इदानीं आदित्यशब्दात् पुनः अपत्येण्ये ण्यप्रत्यये तत्र यकारस्य लोपः, यतोहि अपत्ययकारः वर्तते, अतः तस्य लोपः भवति। रूपं तु तदेव, यतोहि एकयकारः भवत्येव। अपत्यार्थे विद्यमानस्य यकारस्य लोपः, तर्हि आदित्यः इति तत्र एकयकारकं रूपम्। आदित्य य तत्र हलः परस्य अपत्ययकारस्य इति उक्तं खलु अग्रे। अपत्ययकारस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे नाम अपत्यार्थकस्य यकारस्य लोपः स्यात्। परन्तु अत्र तद्धिते परे इति तद्धितः नास्ति, तद्धिते विद्यमानस्यैव यकारस्य लोपः इति। आदित्यशब्दात् पुनः अपत्ये, आदित्यशब्दात् ओके एवमेव। अदितेः अपत्येण्ये आदित्यशब्दात् पुनः अपत्येण्ये। इदानीं तत्र आदित्य य इत्यवस्थायां तत्र यकारस्य लोपः, यतोहि आदित्य इत्यत्रापि
तद्धितयकारः अस्ति इति मत्वा नाम साक्षात् आदित्यशब्दः अपि एकः अस्ति, अदितेः अपत्यम् आदित्यः इत्यपि अस्ति, तदेव मत्वा अत्र उच्यते। नो चेत् तत्र अपत्ययकारः एव न भवेत्, तद्धितपरकत्वमपि न स्यात्। अतः अदितेः अपत्यम् आदित्यः, आदित्य आदित्यस्य पुनः अपत्यं भिन्नापत्यं। तर्हि इदानीम् अदितेः अपत्यम् आदित्य इत्यत्र यः य अस्ति सः अपत्यार्थे यकारः, पुनः अग्रे ण्यप्रत्ययः अस्ति तद्धिते परे, अतः आपत्यस्य जदितेनादिसूत्रेण यकारस्य लोपः। यकारस्य लोपे एकयकारकं रूपं तन्नित्यम्, अत्र विकल्पेन नास्ति। आपत्यस्य जदितेनादिसूत्रेण नित्यं यकारलोपः, अतः आदित्यः इति रूपम् इति अस्य आशयः। एवं तत्र बालमनोरमायाम् अस्ति। एवं प्राजापत्यः इति पत्युत्तरपदात् प्रजापतिशब्दात् ण्ये आदिवृद्धौ यस्येति च इति लोपः दैतेया इति तु असाध्वेव। केचन वदन्ति दितेः अपत्यं दैतेयाः इति। कथं? स्त्रीभ्यो ढक् अस्ति, नाम स्त्रीवाचकशब्देभ्यः तत्र इतश्चान्यः इति सूत्रेण तत्र ढक् प्रत्ययः भवति, तर्हि दैतेय इति भवेत् खलु इति चेत् तत्र तादृशं रूपम् असाध्वेव। यतोहि विशिष्य दितिशब्दनिमित्तमेव एतत् सूत्रं रचितं खलु, नाम अस्मिन् सूत्रे दितिशब्दः विशिष्य अस्ति, तत्र तु इतश्चान्यः स्त्रीभ्यो ढक् इति कामन् सामान्यं सूत्रं तत्, अतः तेन विधीयमानः ढक् प्रत्ययः अत्र न भवति। किमर्थं? विशिष्य उक्तत्वात्, विशिष्य ण्यप्रत्ययः उक्तः दितिशब्दम् उक्त्वा, अतः प्राग्दीव्यतीयेषु अर्थेषु ततः अग्रे अर्थः अपेक्षते चेत् क्रियतां नाम, परन्तु तावत्पर्यन्तं ये अर्थाः सन्ति तेषु तु दितिशब्दात् ण्यप्रत्ययः करणीयः। ण्यप्रत्ययः क्रियते चेत् दैत्यः इत्येव रूपं, दैतेय इति न भवति। तर्हि दैतेय इति कथं साधु इति चेत् यदि अवश्यं साधुत्वं साधनीयमेव इति यदि साधुत्वश्रद्धा जाड्यमस्ति, इत्युक्ते कथञ्चिदपि साधुत्वं साधनीयमेव भोः इति यदि तथा श्रद्धा जाड्यम् इति उच्यते। मम तथा तत्र आग्रहः अस्ति, अवश्यं तत्र साधुत्वं कथञ्चिदपि, यतोहि उक्तं तर्हि मुखात् निस्सृतं चेत् साधुत्वं प्रतिपादनीयमिति कस्यचित् आग्रहो भवति खलु, कथञ्चिदपि साधयतु भवान् इति कश्चित् वैयाकरणस्य समीपं गत्वा वदति। अशुद्धम् उक्तवान्, परन्तु कथञ्चित् साधयतु भवान्, यतोहि मया उक्तं। तादृशसन्दर्भे साधुत्वश्रद्धा जाड्यम् इति, अतः कथञ्चिदपि तत्र साधुत्वं सम्पादनीयमिति यदि तथा दैतेयशब्दविषये श्रद्धारूपजाड्यं यदि वर्तते, तर्हि साधुत्वसम्पादनार्थम् एकः उपायः अस्ति, एकं महद् अस्त्रमस्ति, पृषोदरादीनि यथोपदिष्टम् इति एकं सूत्रमस्ति। तत्र भवान् पातयतु एतं शब्दं, तर्हि कथञ्चित् साधुत्वं सम्पादयितुं शक्यते। पृषोदरादिगणे तत्र विपरीतविचित्रशब्दाः सन्ति, ते कथमपि साधयितुं शक्यन्ते। अतः तस्मिन् गणे एतं शब्दं पठतु, क्षिपतु, तर्हि तेन साधुत्वं वक्तुं शक्यते इति। तथा श्रद्धा जाड्यम् यदि अस्ति, साधुत्वम् अवश्यं सम्पादनीयम्, अवश्यं तत्र दैतेय इति शब्दः कथञ्चित् साधनीय एव इति यदि आग्रहः स्यात्, तर्हि पृषोदरादीनि यथोपदिष्टम् इति तन्निमित्तम् एकं सूत्रम् अस्ति, तत्र साधुत्वं सम्पादयतु इति समाधानम् उक्तम्। एतत् तथा साधुत्वश्रद्धा जाड्यमस्ति चेत्, नो चेत् दैतेयः इति असाध्वेव, तदेव प्रथमम् उक्तं। दैतेय इति प्रयोगः न भवति। पुनः तत्त्वबोधिन्यां भिन्नप्रकारेण साधितं, तद् अग्रे पठिष्यामः। इदानीं तत्त्वबोधिन्यां दित्यदित्या पतिशब्दस्य उत्तरपदशब्देन बहुव्रीहिं कृत्वा पश्चात् द्वन्द्वः कार्यः।
न तु द्वन्द्वोत्तरं बहुव्रीहिः इत्याह। इदानीं पतिशब्दस्य उत्तरपदे शब्देन सह आदौ बहुव्रीहिसमासः करणीयः। पतिः उत्तरपदं यस्य तत् एवं रूपेण आदौ बहुव्रीहिसमासं कृत्वा अनन्तरं सर्वेषां द्वन्द्वः करणीयः। पतिश्च दितिश्च अदितिश्च आदित्यश्च पत्युत्तरपदश्च एवं रूपेण एतेषां समाहारः इति समाहारद्वन्द्वः करणीयः। आदावेव द्वन्द्वः न करणीयः। नाम द्वन्द्वं कृत्वा अनन्तरं बहुव्रीहिसमासः नैव करणीयः इति अस्य तात्पर्यं। पत्युत्तरपदाच्च इति। पत्युत्तरपदम् इति किमर्थम् उक्तं? पत्यन्तमित्येव उच्येत। पतिशब्दः उत्तरपदम् इत्येव किमर्थम् इति चेत् तत्र पत्यन्तादित्युच्यमाने बह्वच् पूर्वादपि स्यात् इति उत्तरपदग्रहणं कृतम्। उत्तरपदं पूर्वपदम् इति सामान्यतः तत्र बहुदीर्घं पदं न भवति। उत्तरपदं यथा पतिः इति शब्दः अस्ति तादृशमेव किञ्चित् लघुपदं भवति पूर्वपदं। यदि पत्यन्तमिति स्वीक्रियेत तर्हि पूर्वपदं दीर्घमपि भवितुमर्हति, तत्र बह्वच्कं पदमपि भवितुमर्हति। अतः तद् भ्रमनिवारणाय उत्तरपदशब्दनिवेशः कृतः, नाम पत्युत्तरपदम् इति उच्चारितं। नो चेत् पत्यन्तात् इति वक्तुं शक्यते स्म, लाघवमपि भवति। पत्यन्तः इत्युक्ते प्रजापतिशब्दः अपि पत्यन्त एव। अतः इष्टं सिद्ध्यति खलु इति चेत् प्राजापत्यः इत्यत्र सिद्ध्यति, परन्तु तस्मात् पूर्वमपि किमपि पदमस्ति, दीर्घं पदमस्ति, तदापि तत्र ण्यप्रत्ययः स्यात्। अतः तद्वारणार्थं तद्भ्रमवारणार्थं तत्र पत्यन्तादिति नोक्तं, पत्युत्तरपदादिति उक्तं। नाम बह्वच् पूर्वात् न स्यात्। तत्र पतिशब्दः अस्ति तर्हि तादृशमेव लघुपदं किञ्चित् स्यात्, तदर्थं तत्र पत्युत्तरपदमिति उक्तम् इति अस्य आशयः। इदानीं दैत्यः इति। ननु दितेः देवताद्यर्थे ण्यः सावकाशः। दितेः देवता इत्यर्थे देवताद्यर्थे ण्यप्रत्ययः सावकाशः। दितेः अपत्यमित्यर्थे इतश्चानिनः इति तत्र ण्यप्रत्ययः सावकाशः अपत्यार्थे। दैतेय इत्यादौ, नाम दितेः देवताद्यर्थे ण्यप्रत्यये दैत्यः इति रूपं, दितेः अपत्यमित्यर्थे इतश्चान्यः इति ढक्प्रत्यये दैतेय इति रूपम्। एवं रूपेण तत्र अपत्यार्थे दितिशब्दात् ढक् सावकाशः इति चेत् इदानीं दितेः अपत्यमित्यर्थे नाम तत्र एवमेव उक्तं, दितेः अपत्यमित्यर्थे उभय प्रत्ययः प्राप्तः, नाम उभौ प्रत्ययौ प्राप्तौ। कौ प्रत्ययौ? स्त्रीभ्यो ढक् इति तदधिकारे ढक् प्रत्ययः, एवं दित्यदित्यादिसूत्रेण ण्यप्रत्ययश्च। किं करणीयम् इति चेत् विप्रतिषेधे परं कार्यं चेत् ढक् स्यात्, ढक् चेत् पुनः दैतेय इति अनिष्टं भवति। अतः मैवम्, अतः एवं नास्ति। किं भवेत्? न्यादयोऽर्थविशेषलक्षणात् अणपवादात् पूर्वविप्रतिषिद्धम् इति भाष्ये पूर्वविप्रतिषेधाश्रयणात्। अत्र विप्रतिषेधे परं कार्यं न, विप्रतिषेधे पूर्वं कार्यं स्वीकृतं। कथं पूर्वं कार्यं कथं स्वीकर्तुं शक्यते इत्युक्ते तत्र न्यादयः नाम ण्यप्रत्ययः प्रकृते अर्थविशेषलक्षणात् अणपवादात् पूर्वविप्रतिषिद्धम् इत्युक्ते पूर्वविप्रतिषेधेन अत्र ण्यः इति अपवादः, ण्यप्रत्ययः अपवादः अस्ति। यतोहि विशेषविहितत्वात् ण्यप्रत्ययः अपवादो भवति, अतः तत्र परापेक्षया अपवादः बलवान् भवति। अतः अत्र पूर्वविप्रतिषेधः सिद्धो भवति। विप्रतिषेधे परं कार्यं न, विप्रतिषेधे पूर्वं कार्यं भवति। यतोहि अत्र अपवादः भवति, ण्यप्रत्ययः स एव बलवान् भवति इति तत्र भाष्यानुसारं दैत्यः इति शब्दः साधितः।
अर्थविशेषे किं तत्र अर्थविशेषे न्यादयो भवन्ति इति उक्तं खलु तत् कथम् इति चेत् औष्ट्रपतम् इति अस्ति। उष्ट्रपतिर्नाम पत्रम्, उष्ट्रपतिः इत्युक्ते पत्रं, तस्येदमित्यर्थे पत्राद्भर्युपरिषदश्च इति अञ् प्रत्ययः उक्तः। इह पूर्वप्रतिषेधेन तस्येदमित्यर्थे न्यः न भवति। अतः अत्र नाम इदानीं दितेः अयम् इत्यर्थे नाम इदमर्थे तस्येदमित्यर्थे अत्र ण्यप्रत्ययः न भवति। किमर्थम् इत्युक्ते इदमित्यस्य सामान्यार्थत्वात्। इदम् इति कस्यापि वक्तुं शक्यते। तस्य इदम्, इदानीं दितेः अपत्यमस्ति, दितेः इदं, दितेः अयं, दितेः लेखनी अस्ति, दितेः पुस्तकमस्ति, दितेः इदं, सर्वत्रापि इदम् इदम् इति वक्तुं शक्यते खलु। इदं नाम अयम्, इयम्, इदं त्रिषुलिङ्गेषु। अतः इदम् इति सामान्यार्थः, परन्तु अत्र विशिष्टार्थे प्राग्दीवेतीयेषु अर्थेषु इत्युक्ते विशिष्टार्थेषु अत्र ण्यप्रत्ययः उक्तः, न तु सामान्यार्थे इति। सामान्यार्थः इति सर्वत्र भवति। अतः सामान्यार्थे तस्येदमिति अर्थे अत्र ण्यप्रत्ययः न भवति इति तत्र न्यादयो अर्थविशेषलक्षणादिति यद् भाष्यमस्ति तद् भाष्यप्रामाण्येन अत्र इदमित्यर्थे ण्यप्रत्ययो न भवति इति उक्तम्। इदमित्यस्य सामान्यार्थत्वात्। तर्हि कथं तर्हि दैतेयः, दैतेयः इति श्रूयते, तत् कथम् इति चेत् अत्र आहुः। दैतेयः इति शब्दः कथञ्चित् साध्यते। कथं? तत्र दितिशब्दात् ढक् प्रत्यये न। कथं? कृदिकारादक्तिनः इति दितिशब्दात् तत्र ङीष् प्रत्ययः क्रियते। दितिशब्दात् कृदिकारादक्तिनः इति ङीष् प्रत्यये विकल्पेन ङीष् प्रत्ययो भवति। यथा तत्र रात्रिः रात्रि इति भवति, तद्वत् विकल्पेन अत्र ङीष् प्रत्ययः भवति। ङीष् प्रत्ययः भवति चेत् दिति इति शब्दः निष्पन्नः। दिति इति शब्दः अस्ति चेत् इदानीं स्त्रीभ्यो ढक् भवितुम् अर्हति। स्त्रीभ्यः ढक् इति ढक् प्रत्ययो भवति, तर्हि दैतेय इति तत्र रूपं भवति। इदानीं ण्यस्तु न भवति, इदानीं ण्यप्रत्ययो न भवति। किमर्थम् इति चेत् अत्र दिति शब्दः नास्ति खलु। इदानीं दिति शब्दः अस्ति। सूत्रे तावत् दित्यदित्या इत्यादि दिति इति विवक्षितं। यद्यपि तत्र समासे न ज्ञायते, परन्तु दितिशब्दः ह्रस्वः, अदितिशब्दः ह्रस्वः। अतः अत्र सूत्रे दितिशब्दः अस्ति। अतः दितिशब्दः चेत् तदा स्त्रीभ्यो ढक् भवति, दैतेय इति साध्यते। पूर्वं तावत् दैतेय इति कथं साधितं? पुरुषोदरादित्वात् साधितं बालमनोरमायाम्। अत्र दैतेय इति रूपं कथं साध्यते? कृतिकारादक्तिनः इति ङीष् प्रत्ययं कृत्वा पुनः स्त्रीभ्यो ढक् इति ढक् प्रत्ययः क्रियते। तदेव दिति इति ह्रस्वः अस्ति चेत् इदानीं ण्यप्रत्ययो भवति। दित्यदित्यादि सूत्रेण ण्यप्रत्ययो भवति। दिति इति दीर्घः अस्ति चेत् स्त्रीभ्यो ढक् इति ढक् प्रत्ययः। व्याख्यानमेव। नो चेत् उभयमपि स्वीकर्तुं शक्यते खलु। न तदा तु दैत्य इत्येव रूपं भवति। दैतेय इति साधनीयं खलु। तत् श्रद्धाजाड्यमस्ति, तदर्थमेव प्रयासः। दैतेय इति रूपं कथं साध्यते एतदर्थमेव इदानीं शीर्षासनं क्रियमाणमस्ति। तस्याः अनित्यत्वात् इति उक्तं खलु। तदेव अग्रे अस्ति, पश्यतु। लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात्। अग्रिमपङ्क्तिः भवतः समाधानं कथयति। तत्रैव ण्यस्तु न भवति लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात्। न च अन्तादिवच्च इति भवतु। तर्हि अन्तादिवच्च इति अस्ति खलु। योऽयमेकादेशः तस्य पूर्वस्य अन्तवत् परस्य आदिवत्। अन्तादिवच्च इति सूत्रेण पूर्वस्य अन्तवद्भावेन तत्र ह्रस्वैकारान्तत्वं भवति खलु इति चेत्
पूर्वस्य अन्तवाद्भावेन स्यादेवण्यः इति न भ्रमितव्यम्। अन्तादिवच्चैति सूत्रेण पूर्वान्तोद्भावेन ह्रस्वः अस्ति, अतः ण्यप्रत्ययो भवति इति न भ्रमितव्यम्। किमर्थम्? दितिशब्दात् ङीषि कृते यस्येति च इति लोपेन किं भवति? एकादेश एव नास्ति। इदानीं पश्यतु किं जातं। दिति शब्दात् ङीष् प्रत्ययः कृतः, तर्हि किं जातं? दिति इ इति वर्तते। इदानीम् इकारस्य लोपः कथं? सवर्णदीर्घो वा इकारस्य लोपो वा? दिति शब्दात् कृतिकारादक्तिनः इति ङीष् प्रत्ययः क्रियते, प्रक्रिया कथं भवति? दिति इ इति भवति। इदानीं सवर्णदीर्घः प्राप्तः, यस्येति च इति लोपः, तर्हि यस्येति च इति विशिष्यविहितत्वात् तेन लोपो भवति। तर्हि दिति इति इकारस्य लोपे दित् इ दिति इति सिद्धम्। अन्तादिवच्च इति कदा भवति? यदि सवर्णदीर्घः स्यात् खलु। योऽयमेकादेशः तस्य पूर्वस्य अन्तवत् परस्य आदिवत्, अत्र एकादेश एव नास्ति। यस्येति च इति इकारस्य अपहारः, इकारस्य लोपः, अतः तदेव उच्यते दितिशब्दात् ङीषि कृते यस्येति च इति लोपेन सवर्णदीर्घाभावात्, सवर्णदीर्घ एव नास्ति, एकादेशः नास्ति, तर्हि अन्तादिवच्च इति न भ्रमितव्यम्। अन्तादिवच्च इति सूत्रं न प्रवर्तते इति। एतावत्। अनन्तरम् आदित्यशब्दात् ण्यप्रत्यये आदित्य य इत्यवस्थायां यस्येति च इति अकारलोपे आदित्यु य इत्यवस्थायां हलोयमां यमि लोपः इति पाक्षिकलोपः, अतः आदित् य इति एकयकारं रूपं भवति। न च अल्लोपस्य स्थानिवत्वम्। आदित्य य, इदानीम् अकारस्य यस्येति च इति लोपो जातः खलु। आदित्य इत्यत्र अकारस्य यस्येति च इति लोपो जातः। लोपानन्तरम् इदानीं हलोयमां यमि लोपः इति सूत्रेण पूर्वयकारस्य लोपं कर्तुम् इच्छामः। प्रथमं कथमस्ति? आदित्य य इति वर्तते। इदानीं यस्येति च इति सूत्रेण आदित्य इत्यत्र अकारस्य लोपः, तर्हि आदित्यु य इति वर्तते। इदानीम् अचः परस्मिन् पूर्वविधौ इति स्थानियोद्भावः अस्ति। कथं? परनिमित्तः अचः आदेशः अकारस्य यस्येति च इति लोपरूपः आदेशः स्थानिवत् स्यात्, अकारवत् स्यात्। स्थानिभूतादचः पूर्वत्वेन दृष्टस्य यकारस्य हलोयमाम् इति लोपे कर्तव्ये इति अल्लोपस्य, नाम यस्येति च इति अकारलोपस्य स्थानिवद्भावः भवति चेत् हलोयमां यमि लोपः इति सूत्रेण यकारस्य लोपः कथं भवति इति प्रश्नः। प्रश्नः अवगतः? अचः परस्मिन् पूर्वविधौ इति सूत्रम् अवगन्तव्यम्। कथम्? आदित्य प्लस य इति अस्ति। आदित्य प्लस य। इदानीं यस्येति च इति सूत्रेण तद्धिते परे, परनिमित्ते तद्धिते परे आदित्य इति अकारस्य लोपः, तर्हि किं जातम्? इदानीम् आदित्यु य इति अस्ति। इदानीं वयं किं कर्तुम् इच्छामः? हलोयमां यमि लोपः इति सूत्रेण आदित्यु इत्यत्र यकारस्य लोपं कर्तुम् इच्छामः, परन्तु अचः परस्मिन् पूर्वविधौ इति आगच्छति। अत्र स्थानियोद्भावः यस्येति च इति अकारलोपस्य स्थानियोद्भावः, नाम अकारलोपः जातः खलु। लोपस्य स्थानियोद्भावः इत्युक्ते अकारः आगच्छति। अकारः आगच्छति चेत् हलोयमां यमि लोपः भवति वा? मध्ये अकारेण व्यवधानमस्ति खलु। हलः परस्य यमः लोपः वा स्याद् यमि, तथा वक्तुं न शक्यते। मध्ये अकारः भवति इदानीं स्थानियोद्भावेन। स्थानियोद्भावः कथं? परनिमित्तः तद्धितनिमित्तः अचः आदित्य इत्यत्र अकारस्य लोपरूपः आदेशः केन सूत्रेण? यस्येति च। यस्येति च इति सूत्रेण अकारस्य लोपरूपः आदेशः स्थानिवत् स्यात्, अकारवत् स्यात्।
स्थानिभूतात् अचः पूर्वत्वेन दृष्टस्य आदित्यु इति यकारस्य लोपे कर्तव्ये केन हलो यमाम्यमि लोपः इति सूत्रेण लोपे कर्तव्ये किं जातं स्थानियोद्भावः जातः स्थानियोद्भावः जातः चेत् अकारः आगतः अकारः अस्ति चेत् लोपो न भवति हलो यमाम्यमि लोपः इति सूत्रेण अकारेण व्यवधानात् अवगतं वा इदानीं पुनः वक्तव्यं वक्तव्यं चेत् वदामि अवगतं चेत् न वदामि अतः इदानीं स्थानियोद्भावेन अकारः आगतः यकारस्य लोपो न भवति खलु इति प्रश्नः प्रश्ने अचः परस्मिन् पूर्वविधौ इति सूत्रस्य निषेधसूत्रम् अस्ति किं सूत्रं नपदान्तद्विर्वचनवरे यलोप स्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु यलोपे कर्तव्ये परनिमित्तः अजादेशः न स्थानिवत् इति उक्तमस्ति खलु इदानीं हलो यमाम्यमि लोपः इति सूत्रेण यकारस्य लोपं कर्तुम् इच्छामः लोपे कर्तव्ये परनिमित्तः अजादेशः न स्थानिवत् स्थानिवद्भावः न भवति चेत् अकारस्य लोपः जातः सः पुनः आनेतुं न शक्यते लोपः जातश्चेत् हलो यमाम्यमि लोपः इति लोपः अवश्यं भवति अतः यकारस्य लोपे एकयकारकं रूपं भवति इति अतः यलोपे नपदान्त इति तन्निषेधात् पुनश्च पूर्वत्रासिद्धे न स्थानिवत् तदपि अस्ति पूर्वत्रासिद्धविषये स्थानिवद्भावः नास्ति इति तदपि उक्तं हलो यमाम्यमि लोपः इति तत्र पूर्वत्रासिद्धविषयो भवति अतः तत्र तु स्थानिवद्भावः एव नास्ति नाम यदा वयं हलो यमामिति लोपं कर्तुम् इच्छामः तदा स्थानिवद्भावः एव न भवति किमर्थं पूर्वत्रासिद्धे विषये स्थानिवद्भावः नास्ति इति उक्तम् अतः तेनापि समाधानं वक्तुं शक्यते एवं नपदान्त इति निषेधेनापि स्थानिवद्भावस्य अभावं वक्तुं शक्नुमः इति अवगतं तर्हि बालमनोरमा तत्त्वबोधिनी च सम्पन्ना इदानीं मूलं यमाच्च इति काशिकायां यमाच्च इति वस्तुतः भाष्यादिषु एतद्वार्तिकं वा वाक्यं वा नास्ति भाष्ये तु इदं न दृश्यते इति भावः काशिकायां दृश्यते तत्र याम्यः इति रूपं साधितं नाम यमाच्च यमशब्दादपि ण्यप्रत्ययो भवति इति तत्र काशिकायाम् उक्तं नाम यमस्य अपत्यम् अपत्यादि इत्यर्थे तत्र याम्यः यम य यमण्य यमय आदिवृद्धौ याम य यस्येति च इति अकारलोपे यामय याम्य अतः याम्यः इति याम्यः नाम यमस्य अपत्यादि इत्यर्थः ओके इदानीं तत्र तत्त्वबोधिन्यां पश्यन्तु काशिकायामिति भाष्ये तु न दृष्टमिति भावः अण्णन्तात् स्वार्थिकेन शञा प्रयोगः सूपपादः स्त्रियां ङीष् न भवति शितां ङीषः अनित्यत्वात् ज्ञानयोः फलभेदज्ञापनाय स्त्रीलिङ्गमुदाहरति अस्तु इदानीं वस्तुतः भाष्ये तु इदं वाक्यं न दृश्यते इति उक्तं तर्हि याम्यः इति कथं साधनीयम् इदानीम् उदाहरणं व्यवहारे अस्ति चेत् कथं साधनीयम् इत्युक्ते तत्र यमस्य अपत्यं तस्यापत्यम् इति सूत्रेण अण् प्रत्यये यामः यमस्य अपत्यं यामः इति कृतं पुनः यामस्य भावः अथवा स्वार्थे शञ् प्रत्यये याम्यः याम्यम् एवं रूपेण तत्र रूपं साधयितुं शक्यते इति तत्र अण्णन्तात् स्वार्थिकेन शञा प्रयोगः सूपपादः नाम सुष्ठु उपपादयितुं शक्यः इति तत्र समाधानान्तरम् उक्तं स्त्रियां ङीष् न भवति शितां ङीषः अनित्यत्वात् स्त्रियां ङीष् न भवति
किमर्थम् इत्युक्ते शितां तत्र ङीषः अनित्यत्वात् शञ्प्रत्ययः कृतः। याम्य चिन्तयन्तु इदानीं यामशब्दात् शञ्प्रत्यये याम्य इति साधितं। स्त्रीलिङ्गे किं भवति? यमस्य अपत्यं स्त्री इति अस्ति, तर्हि याम्य इत्यस्मात् ङीष् भवति वा? यतो षित् अस्ति खलु, षित्तस्य षिद्गौरादिभ्यश्च इति ङीष् प्राप्नोति खलु इति चेत् तत्र स्त्रियां ङीष् न भवति। किमर्थम् इति चेत् षितां ङीषः अनित्यत्वात्, षित् प्रत्ययानां ङीष् अनित्यः इति वर्तते। अतः अत्र षित् प्रत्ययः अस्ति शञ्, अतः षित् प्रत्ययं निमित्तीकृत्य अत्र ङीष् न भवति इति एकं समाधानम्। अतः एकस्य दोषस्य निवारणे अपरः दोषः, एकस्य दोषस्य निवारणे अपरः प्रयासः, एवं तत्र प्रयासाः कृताः। कोऽपि प्रश्नः अस्ति? पेटिकायां कोऽपि प्रश्नः आगतः नास्ति? अस्तु। परत्वात् ढक् इति वक्तव्यं। तत्र लुक् इति केन लुक् लुक् नास्ति खलु, कदाचित् मुद्रणदोषः। ढक्, परत्वात् ढक्, यतोहि प्रथममस्ति ण्यप्रत्ययः, अनन्तरमस्ति ढक्। यतोहि ढक् प्रत्ययः अन्यत्र चरितार्थः, ण्यप्रत्ययः अपि अन्यत्र सावकाशः, परन्तु द्वितेः अपत्यम् इत्यत्र एकवारमेव ढक् प्रत्ययः प्राप्तः। तर्हि परत्वात् ढक् इति विप्रतिषेधे परङ्कारमिति प्राप्तं, परन्तु तथा न वक्तव्यम् इति उक्तं। किमर्थं? पूर्वविप्रतिषेधात् ण्यप्रत्ययः करणीयः अर्थविशेषे इति उक्तं। अतः तत् दोषः। अनन्तरम् अस्तु, अग्रे वार्तिकं पृथिव्याञाञौ इति वार्तिकं। पृथिव्याः अपत्याद्यर्थे ञ प्रत्ययः अञ् प्रत्ययश्च। तत्र यद्यपि पुल्लिङ्गे व्यत्यासः नास्ति, पृथिव्याः अपत्यं पुमान् पार्थिवः इति ञप्रत्यये वा अञ् प्रत्यये वा रूपं समानमेव। यतोहि अञ् प्रत्ययेपि अ इत्येव अवशिष्यते, ञ प्रत्ययेपि अ इत्येव अवशिष्यते। अञ् प्रत्यये ञकारस्य हलन्त्यं, ञ प्रत्यये चुटु, तर्हि अवशिष्टं किम्? अ इत्येव अवशिष्यते। अतः पुल्लिङ्गे कोऽपि व्यत्यासः नास्ति, परन्तु स्त्रीलिङ्गे व्यत्यासः अस्ति। ञ प्रत्यये टाप् भवति, अञ् प्रत्यये ङीप् भवति। टिड्ढाणञ् अञ् इति उक्तं खलु, अत एव तत्र स्त्रीलिङ्गस्य उदाहरणं दत्तं। पार्थिवा इति भवति कदा? यदा ञप्रत्ययः क्रियते। पार्थिवी इति भवति कदा? अञ् प्रत्यये। पार्थिवा इति अजादित स्टाप् ञ प्रत्यये, पार्थिवी इति टिड्ढाणञ् इति ङीप् कदा? अञ् प्रत्यये। अतः स्त्रीलिङ्गे तत्र रूपभेदः अस्ति इति दर्शयितुम् अथवा प्रतिपादयितुमेव ञाञौ प्रत्यये उक्तौ। वस्तुतः अनुबन्धलोपे कोऽपि तत्र भेदः नास्ति, परन्तु स्त्रीलिङ्गे रूपभेदः भवति इति। इदानीं पृथिव्याः अपत्यं पृथिवी ञ इति अस्ति। पृथिवी ङस् ञ, अनेन वार्तिकेन ञप्रत्ययः प्रातिपदिकसंज्ञा सुपः लुक् पृथिवी ञ इति जातं, ञकारस्य चुटु पृथिवी अ। इदानीम् आदिवृद्धिः पृ इति ऋकारस्य वृद्धिः इत्युक्ते आर्, तर्हि पार् पार्थिव न पार्थिवी खलु, पृथिवी पार्थिवी अ इति जातं। यस्य इति च इति इकारलोपे पार्थिव अ पार्थिव इति जातम्। इदानीं स्त्रीत्वयोक्षायां टाप् प्रत्यये पार्थिवा इति अग्रे विभक्तिकार्ये सिद्ध्यति। पार्थिवी इति कथं? पृथिव्याः अपत्यं स्त्री। तत्र पृथिवी
अन्य, पृथिवी अ, पार्थिवी अ, पार्थिव अ, पार्थिव, इदानीं टिड्ढाणन्यति ङीप्, यस्येति च अकारलोपः, पार्थिवी, पार्थिवी एवं रूपेण विभक्तिकार्ये स्त्रीलिङ्गे भेदः वर्तते। अतः पार्थिवा पार्थिवी उभयथापि साधु, यतोहि प्रत्ययभेदेन उभयमपि भवति। तदेव उच्यते पार्थिवेति बालमनोरमायां पृथिव्याः आपत्यादि विग्रहः ञप्रत्यये चुटो इति नकारः इति आदिवृद्धिः यस्येति च इति लोपः स्त्रियाम् अदन्तत्वाट्टाप् अजादिष्टाप् इति स्त्रियाम्, यतोहि पार्थिव इति भवति अजादिष्टाप्। एवं पार्थिवी इति कथम्? अञि टिड्ढाणन् इति ङीप्, ञप्रत्ययस्यैव विधौ ङीप् न स्यात्। यदि पृथिव्याञाञौ इत्यस्य स्थाने केवलं पृथिव्याञः इति एकः एव प्रत्ययः विधीयेत तर्हि ङीप् भवति वा? पृथिव्याञाञौ इति नोक्तं, पृथिव्याञः केवलम् एकः एव प्रत्ययः उक्तः, केवलं ञप्रत्ययः एव उक्तः, तर्हि ङीप् भवति वा स्त्रीलिङ्गे? अन्यप्रत्ययः नास्ति खलु ञ इति, अतः ङीप् प्रत्ययः न भवति। तदेव उच्यते ञप्रत्ययस्यैव विधौ ङीप् न स्यात्, अञः एव विधौ टाब् न स्यात्। अस्तु, तर्हि ङीप् आवश्यकः खलु, तर्हि पृथिव्या अन्य इति वदामः, ञ प्रत्ययं निष्कासयामः, तर्हि ङीप् एव स्यात्, टाब् न स्यात्, अतः उभयमपि इष्टं, तदर्थं ञाञौ इति उक्तम्। अतः तस्माद् उभयविधिः एतत् सूचनाय स्त्रीलिङ्गोदाहरणमिति बोध्यम्। एतद् वैलक्षण्यं बोधयितुमेव तत्र स्त्रीलिङ्गे मूले उदाहरणद्वयं दत्तं। ञप्रत्यये पार्थिवा, अन्यप्रत्यये पार्थिवी इति तत्र भेददर्शनार्थं तत्र स्त्रीलिङ्गनिर्देशः कृतः। नो चेत् पुल्लिङ्गे तु पार्थिवः पार्थिवः, पुल्लिङ्गे भेदः नास्ति, स्त्रीलिङ्गे एव खलु भेदः। स्त्रीलिङ्गे एकत्र टाप् भवति, अपरत्र ङीप् भवति। पुल्लिङ्गे तु ञप्रत्यये वा अन्यप्रत्यये वा पार्थिवः इत्येव, तत्र कोऽपि व्यत्यासः एव नास्ति। अतः अनयोः ञाञोः ञ अन्यप्रत्ययोः भेदः कुत्र द्रष्टुं शक्यते? स्त्रीलिङ्गे। अतः स्त्रीलिङ्गस्यैव उदाहरणं मूले दत्तं। पुल्लिङ्गे चेत् पार्थिवः पार्थिवः इति समानः इत्यर्थः। अनन्तरं देवाद्यञौ इति एतावत् वयं स्थगयामः। अत्र दित्यदित्यादित्यपत्युत्तरपदान्यः इत्यत्र पत्युत्तरपदम् इति तत्र मुख्यः विषयः। अनन्तरं अदितेः अपत्यम् आदित्यस्य अपत्यं, तत्र कथं प्रक्रिया, यकारस्य लोपः कुत्र भवति, कति यकारकरूपाणि भवन्ति इति विचारः व्याख्याने कृतः। पुनः एकं वार्तिकं काशिकायाम् उक्तं, तत्र यमाच्च इति, तद् अन्यत्र न दृश्यते इति उक्तम्। एवं पृथिव्याञाञौ इति वार्तिकम्। एते विषयाः अद्य अस्माभिः अधिगताः। शान्तिः। हरिः ओम्। तत् श्रीराम कृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्।
सा